Yoga Sutra chant. Patanjala Yoga Sutra पाठः। प्रथमोऽध्यायः। समाधिपादः। अथ योगानुशासनम्। योगश्चित्तवृत्तिनिरोधः। तदा द्रष्टुस्वरूपेऽवस्थानम्। वृत्तिसारूप्यमितरत्र। वृत्तयः पञ्चतय्यक्लिष्टाक्लिष्टाः। प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः। प्रत्यक्षानुमानागमाः प्रमाणानि। विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम्। शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। अभावप्रत्ययालम्बना तमोवृत्तिर्निद्रा। अनुभूतविषया सम्प्रमोषस्मृतिः। अभ्यासवैराग्याभ्यां तन्निरोधः। तत्र स्थितौ यत्नोऽभ्यासः। स तु दीर्घकालनैरन्तर्यसत्कारासेवितो दृढभूमिः। दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञावैराग्यम्। तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यम्। वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः। विरामप्रत्ययाभ्यासपूर्वसंस्कारशेषोऽन्यः। भवप्रत्ययो विदेहप्रकृतिलयानाम्। श्रद्धावीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषां तीव्रसंवेगानामासन्नः। मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः। ईश्वरप्रणिधानाद्वा क्लेशकर्मविपाकाशयैरपरामृष्टपुरुषविशेष ईश्वरः। तत्र निरतिशयं सर्वज्ञबीजम्। स एष पूर्वेषामपि गुरुकालेनानवच्छेदात्। तस्य वाचकः प्रणवः। तज्जपस्तदर्थभावनम्। ततः प्रत्यक्षेतनाधिगमोऽप्यन्तरायाभावश्च। व्याधिस्त्यानसंशयप्रमादालस्याविरतिभ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेन वान्तरायाः। दुःखदौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासा विक्षेपसह भुवः। तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः। मैत्री करुणामुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम्। प्रच्छर्दनविधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थितिनिबन्धिनी। विशोका वा ज्योतिष्मती। वीतरागविषयं वा चित्तं। स्वप्ननिद्राज्ञानालम्बनं वा। यथाभिमतध्यानाद्वा परमाणुपरममहत्वान्तोऽस्य वशीकारः। क्षीणवृत्तेरभिजातस्येव मणेर्ग्रहीतृग्रहणग्राह्येषु तत्स्ततदञ्जनता समापत्तिः। तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः। स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिर्भासा निर्वितर्का। एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता। सूक्ष्मविषयत्वं चालिङ्गपर्यवसानम्। ता एव सबीजः समाधिः। निर्विचारवैशारद्येऽध्यात्मप्रसादः। ऋतम्भरा तत्र प्रज्ञा। श्रुतानुमानप्रज्ञाभ्यामन्यविषयाविशेषार्थत्वात् तज्जः संस्कारोऽन्यसंस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधान्निर्बीजः समाधिः इति समाधिपादः। द्वितीयोऽध्यायः। साधनपादः। तपस्वाध्यायेश्वरप्रणिधानानि क्रियायोगः। समाधिभावनार्थक्लेशतनूकरणार्थश्च अविद्यास्मिता रागद्वेषाभिनिवेशाः पञ्चक्लेशाः। अविद्याक्षेत्रमुत्तरेषां प्रसुप्ततनुविच्छिन्नोदाराणाम् अनित्याशुचि दुःखानात्मसु नित्यशुचि सुखात्मख्यातिरविद्या दृग्दर्शनशक्त्योरेकात्मतेवास्मिता। सुखानुशयी रागः, दुःखानुशयी द्वेषः, स्वरसवाही विदिशोऽपि समारूढोऽभिनिवेशः। ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानहेयास्तद्वृत्तयः। क्लेशमूलकर्माशयो दृष्टादृष्टजन्मवेदनीयः। सतिमूले तद्विपाको जात्यायुर्भोगाः। ते ह्लादपरितापफला पुण्या पुण्यहेतुत्वात् परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः। हेयं दुःखमनागतं द्रष्टुदृश्ययोः संयोगो हेयहेतुः। प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यं विशेषाविशेषलिङ्गमात्रालिङ्गानि गुणपर्वाणि। द्रष्टादृशिमात्रशुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा। कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्त्यो स्वरूपोपलब्धिहेतुः संयोगः। तस्य हेतुरविद्या तदभावात् संयोगाभावो हानं तदृशे कैवल्यम्। विवेकख्यातिरविप्लवा हानोपायः। तस्य सप्तधा प्रान्तभूमिप्रज्ञा। योगाङ्ग अनुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाधयोष्टावङ्गानि। अहिंसा सत्यास्तेय ब्रह्मचर्यापरिग्रहायमाः। जातिदेशकालसमयानवच्छिन्नाः सार्वभौमा महाव्रतम्। शौचसन्तोषतपस्वाध्यायेश्वरप्रणिधानानि नियमाः। वितर्कबाधने प्रतिपक्षभावनम्। वितर्काहिंसादयकृतकारितानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्याधिमात्रा दुःखाज्ञानानन्तफला इति प्रतिपक्षभावनम्। अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः। सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम्। अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम्। ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः। अपरिग्रहस्थैर्ये जन्मकथन्ता सम्बोधः। शौचात् स्वाङ्गजुगुप्सा परैरसंसर्गः। सत्त्वशुद्धिसौमनस्यैकाग्र्येन्द्रियजयात्मदर्शनयोग्यत्वानि च। सन्तोषादनुत्तमसुखलाभः। कायेन्द्रसिद्धिरशुद्धिक्षयात्तपसः। स्वाध्यायादिष्टदेवतासम्प्रयोगः। समाधिसिद्धिरीश्वरप्रणिधानात् स्थिरसुखमासनम्। प्रयत्नशैथिल्यानन्तसमापत्तिभ्यां ततोद्वन्द्वानभिघातः। तस्मिन् सति श्वासप्रश्वासयोर्गतिविच्छेदप्राणायामः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसङ्ख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः। ततः क्षीयते प्रकाशावरणम् धारणासु च योग्यता मनसः त्वविषया सम्प्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः। ततः परमावश्यतेन्द्रियाणाम् इति साधनपादः। तृतीयोऽध्यायः। विभूतिपादः। देशबन्धश्चित्तस्य धारणा। तत्र प्रत्ययैकतानता ध्यानम् तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः। त्रयम् एकत्र संयमः। तज्जयात् प्रज्ञालोकः। तस्य भूमिषु विनियोगः। त्रयमन्तरङ्गं पूर्वेभ्यः। तदपि बहिरङ्गं निर्बीजस्य। व्युत्थाननिरोधसंस्कारयोरभिभवप्रादुर्भावो निरोधक्षणचित्तान्वयो निरोधपरिणामः। तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थतैकाग्रतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः। ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्यैकाग्रतापरिणामः। एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्याताः। शान्तोदिता व्यपदेश्य धर्मानुपाति धर्मी क्रमान्यत्वं परिणामान्यत्वे हेतुः परिणामत्रयसंयमादतीतानागतज्ञानम् शब्दार्थप्रत्ययानाम् इतरेतराध्यासात् सङ्करस्तत्प्रविभागसंयमात् सर्वभूतऋतज्ञानम् संस्कारसाक्षात्करणात् पूर्वजातिज्ञानम् प्रत्ययस्य परचित्तज्ञानम् न च तत्सालम्बनं तस्या विषयीभूतत्वात् कायरूपसंयमात् तद्ग्राह्यशक्तिस्तम्भे चक्षुप्रकाशासम्प्रयोगेऽन्तर्धानम् सोपक्रमं निरुपक्रमं च कर्म तत्संयमात् अपरान्तज्ञानमरिष्टेभ्यो वा मैत्र्यादिषु बलानि बलेषु हस्तिबलादीनि प्रवृत्त्यालोकन्यासात् सूक्ष्मव्यवहितविप्रकृष्टज्ञानम् भुवनज्ञानं सूर्ये संयमात् चन्द्रे ताराव्यूहज्ञानम् ध्रुवे तद्गतिज्ञानम् नाभिचक्रे कायव्यूहज्ञानम् कण्ठकूपे क्षुत्पिपासा निवृत्तिः कूर्मनाड्यां स्थैर्यम् मूर्धज्योतिषि सिद्धदर्शनम् प्रातिभाद्वा सर्वं हृदये चित्तसंवित् सत्त्वपुरुषयोरत्यन्ता सङ्कीर्णयो प्रत्ययाविशेषो भोगः परार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानम् ततः प्रातिभश्रावणवेदनादर्शा स्वादवार्ता जायन्ते ते समाधावुपसर्गाव्युत्थाने सिद्धयः बन्धकारणशैथिल्यात् प्रचारसंवेदनाच्च चित्तस्य परशरीरावेशः उदानजयाज्जलपङ्ककण्टकादिष्वसङ्ग उत्क्रान्तिश्च समानजयाज्ज्वलनम् श्रोत्राकाशयोः सम्बन्धसंयमाद्दिव्यं श्रोत्रम् कायाकाशयोः सम्बन्धसंयमाल्लघुतूलसमापत्तेश्चाकाशगमनम् बहिरकल्पिता वृत्तिर्महाविदेहा ततः प्रकाशावरणक्षयः स्थूलस्वरूपसूक्ष्मान्वयार्थवत्त्वसंयमात् भूतजयः ततोऽणिमादिप्रादुर्भावकायसम्पत्तद्धर्मानभिघातश्च रूपलावण्यबलवज्रसंहननत्वानि कायसम्पत्। ग्रहणस्वरूपास्मितान्वयार्थवत्वसंयमादिन्द्रियजयः। ततो मनोजवित्वं विकरणभावप्रधानजयश्च। सत्त्वपुरुषान्यताख्यातिमात्रस्य सर्वभावादिष्टातृत्वं सर्वज्ञातृत्वं च। तद्वैराग्यादपि दोषबीजक्षये कैवल्यं। स्थान्युपनिमन्त्रणे सङ्गस्मयाकरणं पुनरनिष्टप्रसङ्गात्। क्षणतत्क्रमयोः संयमात् विवेकजं ज्ञानं। जातिलक्षणदेशैरन्यतानवच्छेदात् तुल्ययोस्ततः प्रतिपत्तिः। तारकं सर्वविषयं सर्वथा विषयमक्रमञ्चेति विवेकजं ज्ञानं। सत्त्वपुरुषयोः शुद्धिसाम्ये कैवल्यमिति इति विभूतिपादः। चतुर्थोऽध्यायः। कैवल्यपादः। जन्मौषधिमन्त्रतपःसमाधिजाः सिद्धयः। जात्यन्तरपरिणामप्रकृत्या पूरात्। निमित्तमप्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत्। निर्माणचित्तान्यस्मिता मात्रात्। प्रवृत्तिभेदे प्रयोजकं चित्तमेकमनेकेषां तत्र ध्यानजमनाशयम्। कर्मा शुक्लाकृष्णं योगिनस्त्रिविधमितरेषां ततस्तद्विपाकानुगुणानामेवाभिव्यक्तिर्वासनानां। जातिदेशकालव्यवहितानामप्यानन्तर्यं स्मृतिसंस्कारयोरेकरूपत्वात्। तासामनादित्वं चाशिषो नित्यत्वात्। हेतुफलाश्रयालम्बनैः सङ्गृहीतत्वादेषामभावे तदभावः। अतीतानागतं स्वरूपतोऽस्त्यध्वभेदाद्धर्माणां ते व्यक्तसूक्ष्मा गुणात्मानः। परिणामैकत्वात् वस्तुतत्त्वं। वस्तुसाम्ये चित्तभेदात्तयोर्विभक्तपन्थाः। तद् उपरागापेक्षित्वाच्चित्तस्य वस्तुज्ञाता ज्ञातं। सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभो पुरुषस्यापरिणामित्वात्। न चैकचित्ततन्त्रं वस्तु तदप्रमाणकं तदा किं स्यात्। न तत्स्वाभासं दृश्यत्वात्। एकसमये चोभयानवधारणम्। चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसङ्गस्मृतिसंकरश्च। चितेरप्रतिसङ्क्रमायास्तदाकारापत्तौ स्वबुद्धिसंवेदनम्। द्रष्टुदृश्ययोरुपरक्तं चित्तं सर्वार्थम्। तदसङ्ख्येयवासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात्। विशेषदर्शिन आत्मभावभावनानिवृत्तिः। तदा विवेकनिम्नं कैवल्यप्राग्भारं चित्तं। तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानमेषां क्लेशवदुक्तं। प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेर्धर्ममेघः समाधिः। ततः क्लेशकर्मनिवृत्तिः। तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्यात् ज्ञेयमल्पम्। ततः कृतार्थानां परिणामक्रमसमाप्तिर्गुणानां क्षणप्रतियोगी परिणामापरान्तनिर्ग्राह्यक्रमः। पुरुषार्थशून्यानां गुणानां प्रतिप्रसवकैवल्यं स्वरूपप्रतिष्ठा वा चितिशक्तिरिति इति कैवल्यपादः। पातञ्जलयोगसूत्रं सम्पूर्णम्। ॐ।